मा नमस्ते रुद्रमन्यवौतोदैकवे नमः बाह्यागते नमः जाते दुरशिवातनूरघोरा पापकाशिनी दयानस्तन्वासन्तमया गिरिशन्ताभिषाकशीः जामिगुं गिरिशन्तः ते विभृतवे शिवाङ्गित्रतां गुरुमाहि गुंसेः पुरुषं जगता शिवेन पचतात्वा गिरिशाच्च पदामसि जतानः रूपमिच गतैस्वगुंसुमना असता अध्यवोचदैवका प्रणमो दैव्यो विकगा अयोध्यसर्वाञ्जं वयन्तर्वाचराधान्यो धराचिः परासुवा असौजताम्रो अरुणउतभ्रुः सुमङ्गलः जेतैनगुणरुद्रा अमितो दिक्षुश्रिताः सहस्रशो वैखाकुवेण धीमहे अलौजो वनस्पतिनीलग्रीवो विलोहिता उतैनं गोपा अर्षन्नजः सदृष्टो मृणयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेन्दुके अथोदे अध्यर्थवानो हन्तेभ्यो करन्नमः प्रमुञ्चरन्वनस्वमुभयोराज्ञोर्जाम्मा जार्चते तैकवः पराता भगवोपपा विजयन्धनुः कवृदिनो विशल्यो बाणवा उत अनेशन्यजा इकव आभुरचनिघाङ्गधिः जाते हेतिर्मे जुष्टमास्ते बभूवते धनु तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा परिते धन्वनो हेतिस्मान् विणक्त विश्वतः अतो जैभुजस्तवारे स्मन्निते इतम्मा अवतस्य धनश्वग्नो सहस्राक्षसते खुदे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नाददाय धृणवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानौक्षन्तमुतमानौषितं मानोपधेः पितरं मोदमातरं मानः प्रियस्तन्वो रुद्ररीरिखः मानस्तोगे तनये मान आयुगिमानो गोगुमानो स्वे गुरीरिखः मानोपीरानुद्रभामिनोपधीर्यभिगमन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः श्वेन्दराय त्विधीमते पदीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्णानां पतये नमो नमो बभ्रुषाय व्याधिनानां पतये नमो नमो भवत्यहेत्यै जगतां पतये नमो नमो रुद्राय दतायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो भुवन्तये पारिविस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय व्याधिनां पतये नमो नमो निषाङ्गिणे ककुभाय सेनानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निषाङ्गिनै बुद्धिमते तस्कराणां पतये नमो नमः श्रीकाभ्यो दिघाकुशभ्यो वृणदां पतये नमो नमो श्रीमद्भ्यो नक्ताञ्चभ्यो विकृन्तानां पतये नमः नमः गिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इकुमभ्यो धन्वाभ्यशवो नमो नमः आनन्वारेभ्यः प्रतिदरायेभ्यशवो नमो नमः आक्षद्भ्यो शवो नमो नमो विदेभ्यो विद्युभ्यो नमो नमः शपथभ्यो जागृभ्यशवो नमो नमः शयानेभ्य आसीनेभ्यशवो नमो नमः शिक्षद्भ्यो धावद्भ्यशवो नमो नमः सभाभ्यः सभापतिभ्यशवो नमो नमो श्रेभ्यो शपतिभ्यशवो नमो नमः आभ्याधिनेभ्यो विविध्यान्तिभ्यशवो नमो नमः उगणाभ्यशवो नमो नमो गणेभ्यो गणपतिभ्यशवो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यशवो नमो नमो वृत्तेभ्यो वृत्रपतिभ्यशवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यशवो नमो नमः सेनाभ्यः सेनानिभ्यशवो नमो नमो रथभ्यो अरथेभ्यशवो नमो नमः क्षत्रिभ्यः सङ्ग्रहेभ्यशवो नमो नमो महद्भ्यो अर्भकेभ्यशवो नमः नमस्तक्षभ्यो रथकारेभ्यशवो नमो नमः कुलालेभ्यः कर्मारेभ्यशवो नमो नमो निगादेभ्यः पुञ्जक्षेभ्यशवो नमो नमः स्वरभ्यो मृगेभ्यशवो नमो नमः तुभ्यः स्वपतिभ्यशवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च वधुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपटिने च पुत्रकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च श्रीविष्टाय च नमो मेढुषमाय च भूमते च नमो हृद्वाय च वामनाय च नमो बृहते च परघीयते च नमो वृद्धाय च सवृद्धे च नमः
नमोऽग्र्याय च प्रथमाय च नमः आशवे चाजिगाय च नमः दिव्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वित्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्याय च नमः दोभ्याय च प्रतिधर्याय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वजाय च खल्याय च नमो पन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुखेणाय च सुरथाय च नमः शूराय च वभेदिने च नमो बल्मिने च कवधिने च नमो बर्मिणे च बरूथिने च नमः सुदाय च सुदसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो ऋणवे च प्रवृषाय च नमो निषङ्गिणे च बुद्धिमते च नमः तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः शुच्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च पैशन्ताय च नमः कूप्याय च पट्याय च नमो भिद्र्याय च तृप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्घ्याय च वर्घ्याय च नमो पात्याय च रेक्ष्म्याय च नमो पास्तव्याय च पास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हरियसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः वार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थ्याय च कूल्याय च नमः सप्याय च फेन्याय च नमः जगत्याय च प्रवाज्याय च नमः किग्गुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्ताय च नमः इरेण्याय च प्रवृत्याय च नमो प्रजाय च गोष्ठ्याय च नमस्तल्भ्याय च गृह्याय च नमो हृदजाय च निवेक्ष्याय